अथ सप्तमं दशकम् एवम् देवचतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयम् यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्य जीवात्मकम् यो भूत्स्पीतरजो विकार विकसन् नानासि सृक्षारसः सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयम् बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् कुलस्तस्थिवा तावत् त्वम् जगताम् पते तपतपेत्येवं हि वै वाणी मे न प्रेरणा कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षूद्वीक्ष्य किमप्यनीक्षितवत वाक्यार्थमुत्पश्यत दिव्यं तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतं माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुख भावास्नु भावास्तु दूरङ्गताः सान्द्रानन्दझरी च यत्र ज्योतिः प्रकाशात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपम् विभो यस्मिन्नाम चतुर्भुजा हरिमणिष्यामावदा तत्विषो नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक् प्राप्तथाविधोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते धामनिरस्त सर्वशमलं वैकुण्ठरूपम् जयेत् नानादिव्यवधूजनैरभिवृत विद्युल्लतातुल्यया हृद्यगात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुजसौरभैककुतुकल्लक्ष्मि स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवं तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितम् भास्वत्कोटिलसत्किरीटकटकाद्या कल्पदि प्राकृति श्रीवत्साङ्कितमात्तकंस्तु भमणीछायारुणम् तव रूपमैक्षतविधिस्तत्ते विभो भातु मे कालाम्भोदकलाय चक्रेण चक्रं दिशा आवृण्वानमुदारमन्दहसित स्यन्दप्रसन्नाननं राजत्कम्बुगदारिपङ्कजधर श्रीमद्भुजामण्डलं स्रष्टुस्तुष्टिकरं वपुस् तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा सम्भृत सम्भ्रम कमल भूत्वत्पादपाथोरुहे हर्षवेशवसंवदो निपतितः प्रीत्या भवन् जानास्येव मनीषितम् मम विभो ज्ञानं तदा पादय स्वरूप परमित्या चष्टतन् भजे आताम्रे चरणे विनम्रमथतम् हस्तेन हस्ते स्पृशन् हस्ते बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्यगिरं प्रतोष्य नितर तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयः स भगवन् उल्लासयोल्लाघता श्रीहरये नमः